अथ श्रीमद्भगवद्गीता कर्मयोगो नाम तृतीयोऽध्यायः। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेण योगिनाम्। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषश्रुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशयकर्म सर्वप्रकृतिजयगुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रिये कर्मयोगम् असक्तं स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्याह्यो ह्यकर्मणा शरीरयात्रापि च ते न प्रसिद्धेद कर्मणा। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धना तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वस्तु इष्टकामधो। देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता ते दत्तान् अप्रदायभ्य य भुङ्क्तेस्तेन एव स। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जन्ते ते त्वघं पाप जे पचन्ति आत्मकारणात्। अन्नाद् भवति भूतानि पर्जन्यादन्नसम्भवा यज्ञाद् भवति पर्जन्यो यज्ञकर्मा समुद्भवा। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयतीह अहायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्वात्मात्रतिरेव स्यात् आत्मतृप्तश्च मानवा आत्मन्येव च सन्तुष्ट्या तस्य कार्या न विद्यते। नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न च अस्य सर्वभूतेषु कश्चित् अर्थव्यपाश्रयः। तस्मादसक्तसततं कार्यकर्म समाचर असक्ता हि आचरन् कर्म परम् आप्नोति पुरुषः। कर्मणा एव हि संसिद्धिम् आस्थिता जनकादय लोकसंग्रहमा एव अपि सम्प्रश्यन् कर्तुमर्हसि। यद्यद् आचरति श्रेष्ठः
तत्तत्ते वेतरो जना स यत्प्रमाणं कुरुते लोकस्त्वत् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्त्यम् अवाप्त्यं व्यं कर्तम् एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रिता मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयु इमे लोका न कुर्यां कर्म चेतहं संकरस्य च कर्तास्याम् उपहन्याम इमा प्रजा सक्ता कर्मणि अविद्वांसा यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा सक्ता चिकीर्षु लोकसंग्रहम् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसंगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहंकारा विमूढात्मा कर्तारहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नाविदो मन्दान् कृत्स्नाविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्व विगतज्वर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनसूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेद् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसा सदृशं चेष्टते स्वस्या प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेषे व्यवस्थितो तेयोर्न वशमागच्छ त्वौ ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मास्त्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवम् महाशनो महापाप्मा विद्वेनामिह वैरिणम् धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिर्स्याधिष्ठानमुच्यते एतद्विमोहयत्तेष ज्ञानम् आवृत्य देहिनाम् तस्मात् त्वम् इन्द्रियाणाद्यो नियम्य भरतर्षभ पाप्मानं प्रजहिहेणं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर्
इन्द्रियेभ्यः परं मनः मनस्तस्योपरार्बुद्धिर्यो बुद्धे परतस्तु सा एवं बुद्ध्वे परं बुद्ध्या संस्तभ्यात्मात्मनात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः।